ओम श्री गणेशाय नमः। श्री गणेश मानस पूजा स्तोत्र। वात्सल्य भाजन मगाधिप कन्यकाया मात्सर्य शून्य हृदयेर भुवि भावनीयम्। प्रत्योह जात विनिपातन लब्ध वर्ण मत्योर्जितं हृदि भजामि गणादिनाथ। आवाहयामि गणनाथ मुमा महेश सर्वस्वभूतमपनीत दुरन्तरायम्। योगीन्द्रमानस सरोरुहंस विकास लीला विशेष चतुरं निगमान्तनिष्ठं। माणिक्यमञ्जुलमरीचि मनोज्ञ पार्श्वं सान्द्री भवन्मरकतावलिमेचकाभं। मुक्तामणिप्रकरमे दुरितान्तरालं रत्नासनं तव हृदा परिकल्पयामि। गंगादिपुण्यसरितां परिपूत तीर्थे पाद्यं तवाद्यवधिशून्य समर्पयामि। अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारण सुवारण वक्त्रतुभ्यं। प्रत्याहृतेरखिल पुण्यसरिद्वराभ्यास् तीर्थैर्ददाम्यमलमाचमनं चतुभ्यं। सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम्। आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नमखिलमङ्गलमाननं ते। आनंद निर्भर मनाश्चुलुकीकृताक्षः किं वा भवामि सफलीकृत पुण्यजनमा। कस्तूरिका घुमघुमीकृत चन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं। यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि। जाते सुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरतिरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम्। आराध भजामि तु कदा कृतकृत्यभावम्। स्वामिन ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते। आजल्पुतामलसुवर्तिभिरेधमान मादर्शयामि ननु ते तपनीयदीपं। चोषैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम्। आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि। आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरणद्वय विघ्नहन्तः। कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तम्। पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि। सर्वोपचारपनिवहाश्च समर्पयामि। स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः। नारोग्यमद्य कलये न च भोग्यजातं भाग्यं न वा विषयलम्पटता निदानम्। वैराग्यमेव सुतरामुपलम्बयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात्। इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठति ह भक्त्या।
नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः। अथ श्री प्रदोषस्तोत्राष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रवीम्युपनिषदृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्यजं तोः, सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे, येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढास्, ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां। नित्यं प्रवृद्धि धनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्त इहेव लोके। कैलासशैलभुवनेत्री जगज्जनित्रीं, गौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ, देवः प्रदोषसमये नुभजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पद्मज, स्ताल्नो निद्रिकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्र मृदङ्गवादनपटुर्देवाः समन्तात् स्थिताः, सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं। गन्धर्वयक्षपतगोरगसिद्धसाध्य, विद्याधरामरवराप्सरसां गणाश्च। येऽन्ये त्रिलोकनिलयाः सहभूतवर्गाः, प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अथः प्रदोषे शिव एक एव, पूज्योऽथ नान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिने ज्यमाने, सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः, प्रतिगृहैर्वयोनिन्ये न दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी, तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। वात्सल्यभाजनमगाधिपकन्यकाया, मात्सर्यशून्यहृदयैर्भुवि भावनीयम्। प्रत्योहजातविनिपातनलब्धवर्ण, मत्योर्जितं हृदि भजामि गणाधिनाथम्। आवाहयामि गणनाथमुमामहेश, सर्वस्वभूतमपनीतदुरन्तरायम्। योगीन्द्रमानससरोरुहंसविकास, लीलाविशेषचतुरं निगमान्तनिष्ठं। माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं, सान्द्रीभवन्मरकतावलिमेचकाभं। मुक्तामणिप्रकरमे दुरितान्तरालं, रत्नासनं तव हृदा परिकल्पयामि। गङ्गादिपुण्यसरितां परिपूततीर्थे, पाद्यं तवाद्यवधिशून्य समर्पयामि। अर्घ्यं ददाम्यहमनर्घगुणाभिराम, प्रत्योहवारणसुवारणवक्त्रतुभ्यं। प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यास्, तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं। सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च,
पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नमखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफलीकृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जाते सुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरतिरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध् भजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आजल्पुतामलसुवर्तिभिरेधमान मादर्शयामि ननु ते तपनीयदीपं चोषैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकिगणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तम् पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्य कलये न च भोग्यजातम् भाग्यं न वा विषयलम्पटता निदानं वैराग्यमेव सुतरामुपलम्बयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरादरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रवृद्धि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नुभजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पद्मज स्ताल्नो निद्रिकरो रमा भगवती गेयप्रयोगान्विता
विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलयाः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अथः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्वं जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम् योगीन्द्रमानससरोरुहंस लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवन्मरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरितान्तरालं रत्नासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यास् तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नमखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जाते सुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरतिरैश्च पुष्पैः त्वामरचयन्नमरसंहितसेव्यमानम् आराध् भजामि तु कदा कृतकृत्यभावम् स्वामिन ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आजल्पुतामलसुवर्तिभिरेधमान मादर्शयामि ननु ते तपनीयदीपं चोषैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकिगणमञ्जुलमौलिमाला
नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलम्पटता निदानं वैराग्यमेव सुतरामुपलम्बयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजं तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरादरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रवृद्धि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नुभजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पद्मज स्ताल्नो निद्रिकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्र मृदङ्गवादनपटुर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्ष्यपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अथः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करं वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयं प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायं योगीन्द्रमानससरोरुहंस विकास
लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवन्मरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरितान्तरालं रत्नासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यास् तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नमखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सफलीकृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जाते सुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरतिरैश्च पुष्पैः त्वामरचयन्नमरसंहितसेव्यमानम् आराध् भजामि तु कदा कृतकृत्यभावं स्वामिन् ददाम्यगरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आजल्पुतामलसुवर्तिभिरेधमान मादर्शयामि ननु ते तपनीयदीपं चोषैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकिगणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तम् पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्य कलयेन च भोग्यजातम् भाग्यं न वा विषयलम्पटतानि दानं वैराग्यमेव सुतरामुपलम्बयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजं तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्
ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रवृद्धि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत् पद्मज स्ताल्नो निद्रिकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्र मृदङ्गवादनपटुर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्ष्यपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अथः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम्